ओम मुनित्रयं नमस्कृत्य युक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः कथपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र कारकप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र षड्विंशतितमः पाठः कथपाठः प्रवृत्तः। अस्मिन् पाठे सर्वादौ तावत् ध्रुवमपाये पादानम् इत्यत्र प्रत्युदाहरणविचारः अस्माभिः कृतः। तत्र कारकम् इति कुतः उच्यते इति चेत् वृक्षस्य पर्णं पतति। अत्र सम्बन्धः वर्तते, सम्बन्धस्य कारकत्वं न भवति। सम्बन्धत्वात् वृक्षस्य इति षष्ठी विभक्तिः भवति। अतः वृक्षस्य पर्णं पतति इति तत्र प्रत्युदाह्रियते। तदनन्तरं जुगुप्सा विरामप्रमादार्थानाम् उपसंख्यानम् इति वार्तिकं पठितम्। तत्र जुगुप्साद्यर्थकधातुभिर्योगे जुगुप्सादिविषयस्य अपादानत्वं भवति इति वार्तिकस्य अर्थः दृष्टः। ततः अस्य वार्तिकस्य उदाहरणानि दृष्टानि। पापाज्जुगुप्सते, पापात् विरमति, धर्मात् प्रमाद्यति इति एव। तदनन्तरं भीत्रार्थानां भयहेतुः इति अग्रिमं सूत्रम् अस्माभिः पठितं। सूत्रस्य उदाहरणं दृष्टं यत् भयार्थानां त्राणार्थानां च प्रयोगे भयहेतुः अपादानं स्यात् इति। चोरात् बिभेति, चोरात् त्रायते इति उदाहरणद्वयं पठितं। ततः प्रत्युदाहरणं दृष्टम्। अरण्ये बिभेति त्रायते वा। ततः पराजयरसोढः इति सूत्रं पठितं। सूत्रस्य अर्थः दृष्टः। पराजयेः प्रयोगे असह्यः अर्थः अपादानं स्यात् इति। अध्ययनात् पराजयते इति तत्र उदाहरणं दृष्टं। ग्लायति इति अर्थः च दृष्टः। ततः असोढः किं शत्रून् पराजयते इति दृष्टं। नाम प्रत्युदाहरणम् अभिभवति इत्यर्थः। तदनन्तरं वारणार्थानामीप्सितः इति सूत्रं पठितं। प्रवृत्तिविघातः वारणं भवति इति मूले उक्तं। वारणार्थानां धातूनां प्रयोगे ईप्सितः अर्थः अपादानं स्यात् इति अस्य अर्थः दृष्टः। यवेभ्यः गां वारयति इति उदाहरणं दृष्टं। तत्र प्रत्युदाहरणं दृष्टं। यवेभ्यः गां वारयति क्षेत्रे। अत्र व्याख्यायां केचन विशेषाः दृष्टाः। तत्र कर्तुरीप्सिततमं कर्म तथा युक्तं चानीप्सितम् इति सूत्रद्वयम् अपेक्षितमेव इति प्रतिपादितं। भाष्यकारमते तु इदमपि सूत्रं वारणार्थानामीप्सितः इति प्रत्याख्यातमिति विस्तरेण तत्र दृष्टम्। इति एतावन्तः विषयाः विस्तरेण दृष्टाः। तदनन्तरम् अन्तर्धौयेनादर्शनमिच्छति इति सूत्रम् अग्रे अस्माभिः पठितं। सूत्रस्य अर्थः दृष्टः। व्यवधाने सति यत्कर्तृकस्य आत्मनः दर्शनस्य अभावम् इच्छति तद् अपादानं स्यात्। तस्य अपादानम् इति संज्ञा भवति इति तत्र अस्माभिः दृष्टम्। सूत्रार्थः दृष्टः। उदाहरणं तु मातुर्निलीयते कृष्णः इति पठितं। प्रत्युदाहरणं चौरान्न दिदृक्षते इत्येकं। नाम अन्तर्धौ इति कुतः उक्तं तदर्थं
किञ्च इच्छति ग्रहणम् अदर्शनेच्छायां सत्यां सत्यपि दर्शने यथा स्यात् देवदत्तात् यज्ञदत्तः निलीयते इति तत्र प्रत्युदाहरणविचारः कृतः इति एतावान् विषयः अस्माभिः गते पाठे पठितः। अयं च यः पाठः तस्य पाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। निलीयते कृष्ण इति लिङ्श्लेषणे श्यन्विकरणः इह तु उपसर्गवशात् व्यवधानेन परकर्तृकस्वविषयकदर्शनविरहानुकूलव्यापारे वर्तते। ततश्च कृष्णो मातृकर्तृकस्वविषयकदर्शनविरहाय कुड्यादिना प्रच्छन्नो भवति इति अर्थः। अत्र व्यवधानमाश्रित्य मातृकर्तृकस्वविषयकदर्शनविरहस्य कृष्णेन इष्यमाणतया मातुः अपादानत्वात् पञ्चमी। कर्तृतृतीयापवादोऽयं षष्ठ्यपवादो वा। भाष्ये तु बुद्धिकृतम् अपादानत्वमाश्रित्य इदमपि प्रत्याख्यातम् इत्युक्तम्। इति एतावत्पर्यन्ता च व्याख्या पठिता गते पाठे। अयं षड्विंशः पाठः अस्माकं क्रमे गतपाठः आसीत्। अधुना तावत् कारकप्रकरणस्यास्य 27तमः पाठः अस्माकं क्रमे आरब्धो भवति। तत्र सूत्रम् अधुना अस्माभिः पठनीयं वर्तते। अग्रे आख्यातोपयोगे इत्यस्ति। तत्र पदच्छेदः द्रष्टव्यः। व्याख्याता स्वयं पदच्छेदं तत्र परिचाययन् अस्ति, कथयति। तत्र आख्याता उपयोगे इति छेदः, रीत्या पदच्छेदः क्रियते। ततश्च आख्याता इति तृजन्तात् प्रथमैकवचनं। यथा कर्तृकर्ता भोक्तृभोक्ता तद्वद् आख्यातृ आख्याता पूर्वकात् ख्या इति धातोः त्रिचि सति पुंसि आख्याता इति रूपं सिद्धं भवति। उपयोगपदं व्याचष्टे। उपयोगशब्दस्य कः अर्थः इति मूले कथयिष्यति। उपयोगे इति सप्तम्यन्तं पदं भवति। एवं खलु प्रकृते तद् कारके इति अनुवर्तते। ध्रुवमपाये पादानम् इत्यतः च तत्र अपादानम् इति अनुवर्तते। व्याख्याता कथयति नियमपूर्वकेति, नाम उपयोगपदं व्याचष्टे, नाम उपयोगशब्दस्य कः अर्थः, का व्याख्या, तद् व्याचष्टे, तद् व्याख्याति। एवं खलु। तर्हि किं कथयति? नियमपूर्वकविद्यास्वीकारे, उपयोगः नाम नियमपूर्वकतया विद्यास्वीकारः। विद्यास्वीकारस्य केचन नियमाः भवन्ति। गुरोः सान्निध्ये उपवेष्टव्यं भवति। तत्र नैरन्तर्येण निश्चिते समये अनुशासने च जीवनं संस्थाप्य स्वाध्यायः कर्तव्यः भवति। कथयति नियमपूर्वकेति भाष्ये तथोक्तेरिति भावः, नाम एवं रीत्या अर्थः उपयोगशब्दस्य भाष्ये कृतः वर्तते इति। सम्यक् कथयति
आख्यातेति तृजन्तं व्याचष्टे वक्ता। आख्याता नाम वक्ता। कथयति मूले पश्यन्तु, नियमपूर्वकविद्यास्वीकारे वक्ता प्राक् समुज्ञः स्यात् इति कथयति। अध्यापयिता नाम नियमपूर्वकतया यत्र विद्यास्वीकारः जायमानः वर्तते तत्र वक्ता कः भवति? तत्र वक्ता अध्यापयिता भवति, उपाध्यायः आचार्यो वा भवति। शिष्यस्तु श्रोता भवति प्राधान्येन। सः सतीषु जिज्ञासासु पृच्छति, परन्तु सः श्रोता भवति। एवं खलु। अध्यापयिता इत्यर्थः कथयति अग्रे, उपाध्यायात् अधीते। उदाहरणं द्रष्टव्यं, मूले अस्ति खलु। अर्थं कथयति व्याख्याता, नियमविशेषपूर्वकम् उपाध्यायस्योच्चारणम् अनुच्चारयति इत्यर्थः। तत्र अनुच्चारणं करोति इत्यर्थः। एवं खलु। उपाध्यायः उच्चारयति, सः तस्य अनुच्चारणं करोति, अथवा उपाध्यायस्य सकाशात् अध्ययनं करोति। उपाध्यायः तत्र वक्ता वर्तते इति भावः। कथयति, षष्ठ्यपवादोऽयं। षष्ठीविभक्तिः अत्र प्राप्ता भवति सम्बन्धं पुरस्कृत्य, तद् अग्रे पठिष्यते। परन्तु तस्याः अपवादः एषः भवति। कथयति, भाष्ये तु उपाध्यायात् निर्गतं वेदं गृह्णाति इत्यर्थमाश्रित्य प्रत्याख्यातमिदं। नाम तदेव बुद्धिकृतमपादानं पुरस्कृत्यैव अथवा अपादानं पुरस्कृत्यैव निर्वाहः भवति ध्रुवमुपादेपादानम्। अतः इदमपि भाष्ये प्रत्याख्यातं वर्तते इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं वर्तते, जनिकर्तुः प्रकृतिः इत्यस्ति। तत्र जनिकर्तुः इति षष्ठ्यन्तं पदं भवति। षष्ठीविभक्तेः एकवचनान्तं भवति। प्रकृतिः इति प्रथमान्तं भवति। तत्र जनेः कर्ता जनिकर्ता, एवं खलु। तस्य जनिकर्तुः षष्ठीसमासः भवति। कथयति, जनिः जननम् उत्पत्तिः। व्याख्याता कथयति, जनिर्नाम जननम् उत्पत्तिः। जनी प्रादुर्भावे दैवादिकः अकर्मकः। नाम दिवादिगणे अयं धातुः पठ्यते। यः धातुः जनि इत्यत्र वर्तते। इणजादिभ्यः इण अजादिभ्यः इति भावे इण, भावे इति भावे इण प्रत्ययः अत्र विहितः वर्तते। कथयति, जनिवध्योश्च इति निषेधात् नोपधा वृद्धिः। नाम अणिति परतः सत्यपि जकारोत्तरवर्ती अकारः तस्य वृद्धिः न जायते खलु। अन्यथा जानीहि इति भवति स्म, परन्तु निषेधः अस्ति। तत्सर्वम् अग्रे पठिष्यते। जनेः कर्ता इति विग्रहः। शेषषष्ठ्या समासः। नाम शेषषष्ठीं सम्बन्धषष्ठीं पुरस्कृत्य अत्र समासः उच्यते। कुतः? तृजकाभ्यां कर्तरि इति निषेधस्तु कारकषष्ठ्याः एव वक्ष्यते इति। एवं खलु। नाम षष्ठ्यन्तं तृजन्तेन सह न समस्यते। तर्हि षष्ठ्यन्तं किमस्ति अत्र? जनेः। तृजन्तं किं? कर्ता। तृजन्तेन अकान्तेन च सह। अणुलः वु इत्यस्य स्थाने अका इति भवति खलु, तेन न समस्यते इति। सः निषेधः कारकषष्ठ्याः एव वर्तते। अत्र जनेः कर्ता इत्यत्र कारकषष्ठी नास्ति, एषा सम्बन्धषष्ठी वर्तते। कारकषष्ठी
या कर्तृषष्ठी भवति अथवा कर्मणि षष्ठी भवति अथवा कारकान्तरे कस्मिंश्चित् कारके षष्ठीविभक्तिः विहिता भवति, सा कारकषष्ठी भवति। तत् षष्ठीप्रपञ्चे अग्रे ज्ञास्यते विस्तरेण। परन्तु व्याख्याता अतीव चातुर्येण अधुना आरभ्य एव बीजानि उत्पादयन् अस्ति अग्रिमपठिष्यमाणायाः विभक्तेः। अतः किञ्चिदेतद् यदुक्तं तद् किञ्चित् श्रोतॄणां पठितॄणां वा मनसि भवतु। अग्रे महान्तः विचारः षष्ठीमादाय कर्तव्याः वर्तन्ते इति कृत्वा कथयन् अस्ति। अस्तु, जायमानस्येति तत्र सूत्रार्थः उच्यते मूले। जायमानस्य हेतुः अपादानं स्यात्। जायमानस्य इत्यस्य एव व्याख्यानं करोति व्याख्याता। नाम जायमानस्य इति पदं कथं निष्पद्यते तत् कथयति। जानधातोः कर्तरि लटश्शान च लटश्चतुर्शान च अवप्रथमा समानाधिकरणे तेन श्यन् नाम मध्ये विकरणप्रत्ययः आयाति। ज्ञाजनोर्जा नाम एतेन जन इति धातोः जा इति आदेशः भवति। आने मुगागमः भवति उत्पत्त्याश्रयस्य इत्यर्थः। नाम आनेमुखी सति जायमान इति रूपं सिद्धं भवति। तस्य षष्ठ्यन्तमिदं वर्तते। जायमानस्य कोऽर्थः उत्पत्त्याश्रयस्य, नाम उत्पत्तेः आश्रयभूतः यः वर्तते तस्य इत्यर्थः। ततः कथयति प्रकृतिशब्दं व्याचष्टे इति। प्रकृतिशब्दः सूत्रे यः उक्तः तत् कथयति। हेतुः नाम जायमानस्य हेतुः अर्थात् उत्पत्त्याश्रयस्य हेतुः अपादानं भवति। हेतुः नाम प्रकृतिः, प्रकृतिः नाम हेतुः। उदाहरणे इतोपि स्पष्टी भविष्यति अस्य हेतोः रूपं। ब्रह्मण इत्युक्तं खलु। ब्रह्मण इति तत्र मूले ब्रह्मणः प्रजाः प्रजायन्ते इति। नाम ब्रह्मणः सकाशात् प्रजाः उत्पन्नाः भवन्ति इति भावः। तर्हि प्रकृते जायमानस्य जायमानाः काः प्रजाः, जायमानस्य तत्र हेतुः कः ब्रह्म, तस्य अपादानसंज्ञा भवति। एवं खलु। तत्र जायमानस्य इत्यस्य उत्पत्त्याश्रयस्य इत्युक्तं खलु। उत्पत्तेः आश्रयभूताः काः प्रजाः, तासां हेतुः कः, प्रकृतिः का, ब्रह्म। अतः ततः पञ्चमी विभक्तिः भवति। ब्रह्मणः प्रजाः प्रजायन्ते इति। तत्र काशिकायां गोमयाद् वृश्चिकः जायते इत्यपि अस्ति। तत्र गोमयं जायमानस्य वृश्चिकस्य हेतुभूतम् अपादानसंज्ञकं काशिका कृता विवक्षितं वर्तते। परन्तु प्रकृते तु एकमेव उदाहरणं प्रदत्तं वर्तते। कथयति हिरण्यगर्भः इत्यर्थः। हिरण्यगर्भः नाम तदेव ब्रह्मणः नामान्तरं वेदे अथवा ईश्वरस्य नामान्तरम्। एवं खलु। अग्रे कथयति घटादिषु कुलालादिवत् कुम्भकारादिवत् तस्य प्रजोत्पत्तौ निमित्तकारणत्वम् इति भावः। हेतुः नाम कारणमेव। तत्रापि कीदृशं कारणं? निमित्तकारणं। तर्हि प्रकृते सः कः? ब्रह्म। तद् ब्रह्म वर्तते। तन्निमित्तकारणं ब्रह्म वर्तते। एवं खलु। कथयति वृत्तिकृन्मतम् एतद् अयुक्तम्। एवम् नाम
गतपङ्क्तौ यद् मतम् अस्ति तद् वृत्तिकृतः मतं वर्तते। वृत्ति कार रचयितुः इदं मतं वर्तते। एवं खलु कथयति संयोगविश्लेषसत्त्वेन ध्रुवोपायपादानम् इत्येव सिद्धत्वात्। तथा कथयति चेत् ध्रुवोपायपादानम् इत्यनेनैव खलु सिद्ध्यति। कथयति अतः अत्र मूले हेतुशब्दः उपादानकारणपर एव, नाम निमित्तकारणभूतः नास्ति, उपादानकारणभूतः एषः वर्तते इति अत्र कश्चन भेदः उच्यते। एवं खलु यथा घटः एकं कार्यं वर्तते, तस्य उपादानकारणं भवति मृत्तिका, निमित्तकारणं भवति कुम्भकारः इति उपादानकारणनिमित्तकारणयोः कश्चन भेदः अत्र द्रष्टव्यः। अस्तु, अग्रे उद्ग्रन्थस्थाः केचन विशेषाः सन्ति उच्यमानाः, तान् पठामः। कथयति अतएव भाष्यकैयटयोः गोमयाद् वृश्चिकाः जायन्ते, गोलोमाविलोमभ्यः दूर्वाः जायन्ते इति उदाहृत्य परिणामेषु प्रकृतिद्रव्यावयव अनुस्यूतिसत्त्वेऽपि बुद्धिकृतविश्लेषात् ध्रुवोपायपादानम् इत्येव सिद्धमिति प्रत्याख्यातं सङ्गच्छते। एवं खलु, नाम तत् भाष्ये एतानि उदाहरणानि गोमयाद्वृश्चिकाः जायन्ते इति एतानि उदाहरणानि पुरस्कृत्य प्रत्याख्यानं दृश्यते। कथयति एवञ्च ब्रह्मणः प्रजाः प्रजायन्ते इत्यत्र ब्रह्मशब्देन मायोपहितम् ईश्वरचैतन्यमेव विवक्षितं। तद्धि सर्वकार्योपादानम् इति वेदान्तसिद्धान्तः, नाम ब्रह्म उपादानकारणं भवति इति कश्चन विशेषः अत्र उक्तः। इति जनिकर्तुः प्रकृतिः इति सूत्रम्। अधुना अग्रिमं सूत्रं पठामः। अपादान संज्ञाविधायकमेव भुवः प्रभवः इति। तत्र भुवः इति षष्ठ्यन्तं पदं भवति भू इत्येतस्य, प्रभवः इति प्रथमान्तं पदं भवति। तत्र प्रभवः इति प्रथमाविभक्तेः एकवचनान्तम्। एवं खलु, यद्यपि प्रभुः इति उकारान्तः यः शब्दः भवति तस्यापि प्रथमायां प्रभवः भवति, परन्तु बहुवचने भवति, एकवचने तु न भवति। अतः तद् किञ्चित् अत्र अवधानं कर्तव्यं। भवतु, व्याख्याता कथयिष्यति अग्रे। पूर्वसूत्रे समासनिर्दिष्टमपि, अत्र किं किम् अनुवर्तते चेत् तदेव ध्रुवोपाये पादानम् इत्यतः अपादानम् इत्यनुवर्तते, जनिकर्तुः प्रकृतिः इत्यस्मात् कर्तुः इत्यनुवर्तते। तद्विषये व्याख्याता कथयन् अस्ति, पूर्वसूत्रे समासनिर्दिष्टमपि कर्तृग्रहणम् एकदेशे स्वरितत्वप्रतिज्ञाबलात् इह अनुवर्तते। नाम समस्तपदम् अस्ति जनिकर्तुः, तस्मात् तस्य समस्तपदस्यापि एकदेशात् एकदेशः जनिः क्षन्तव्यः कर्तुः इति तावत्, नाम कर्तृशब्द एव अत्र अनुवर्तते इति भावः। तदाह भूकर्तुरिति। तत्र मूले कथयति खलु भवनं भूः, व्याख्याता अपि कथयति भवनं भूः। सम्पदादित्वात् क्विप्, अस्मिन् अर्थे अत्र क्विप् इति प्रत्ययः, कृतप्रत्ययः भूधातोः क्रियते, तदनन्तरं कृदन्तत्वात् अस्य प्रातिपदिकत्वं सम्पद्यते। अतः भवनं भूः, भुवः कर्ता भूकर्ता तस्य इत्यर्थः।
भूकर्तुः इत्यर्थः। प्रभवः कथयति प्रभवति, प्रभव इत्यस्य अर्थं कथयति प्रभवति इति प्रभवः, अर्थात् प्रभवति प्रथमं प्रकाशते अस्मिन् इति प्रभवः। यस्मिन् प्रथमं प्रकाशते, प्रथमतया प्रकाशते, सः प्रभवः भवति। कथयति प्रथमप्रकाशस्थानम् इत्यर्थः। यत्र प्रथमतया यत्किमपि दृष्टं भवति अथवा यत्र प्रथमतया यत्र यस्य उद्भवः अथवा दर्शनं जायते, सः प्रभवः। कथयति प्रभवति इत्येतस्य किं कथयति प्रभवति इत्यस्य उत्पद्यते इत्यर्थे तु असङ्गतिः। उत्पद्यते इति अर्थः नास्ति, प्रथमं प्रकाशते इति अर्थः। कुतः? तत्र अनुत्पत्तेः इति एषः अर्थः पौराणिकप्रसङ्गमादाय प्रसङ्गं पुरस्कृत्य स्वीकृतः वर्तते। पश्यन्तु, तत्र मूले एतद् उदाहरणं दत्तं, ततः पूर्वं सूत्रार्थः अत्र द्रष्टव्यः। कः? भूधातोः कर्ता प्रभवः यदि, नाम उत्पत्तिस्थानं यदि अस्ति, तर्हि तस्य आपादानसंज्ञा भवति इत्युच्यते इति सूत्रस्य अर्थः। सम्यक्। अथ उदाहरणं किं दत्तं मूले? हिमवतो गङ्गा प्रभवति इति। तर्हि अत्र उत्पद्यते इति अर्थः न भवति, परन्तु प्रथमं प्रकाशते इति अर्थः भवति इति एषः कथयति। एवं खलु? नाम प्रथमतया यस्मिन् स्थाने प्रकाशते तत्र गङ्गा न उत्पन्ना वर्तते। क्व? हिमालये हिमवान् यः वर्तते तत्र प्रथमतया गङ्गा नोत्पन्ना वर्तते, परन्तु तत्र प्रथमतया सा प्राकाश्यम् आगता वर्तते इति भावः इत्यस्ति कश्चन विशेषः। नाम तत्र कः विशेषः इति चेत्, पौराणिकचिन्तनानुसारम् अथवा दर्शनानुसारं तत्र शिवस्य जटाभिः गङ्गायाः तत्र उत्पत्तिः जायते, जटासु उत्पत्तिः जायते, ततः हिमालये पतति, ततः भुवि सर्वत्र प्रसरति इति। अतः उत्पत्तिः हिमालयः नास्ति, उत्पत्तिः शिवस्य जटास्थानं वर्तते। एवं खलु? इति पौराणिकः विषयः। साक्षात् पश्यामश्चेत्, नाम गत्वा तत्र हिमालये पश्यामश्चेत् तत्रैव प्रकृति, तस्यां प्रकृतौ एव तस्याः नद्याः उत्पत्तिः, ततः एव आरभ्यते, पर्वतेषु एव तत् जलं नाम आकाशात् तत्रैव पतति, ततः एव सङ्कलनं भूत्वा ततः एव तस्य तत्र उत्पत्तिस्थानादेव अग्रे तत् प्रवहति। नाम यथा पर्वतेषु अन्यत्रापि जलं लब्धं भवति, गङ्गा शिवस्य जटातः आगता, तर्हि अन्याः नद्यः वर्तन्ते, सामान्याः नद्यः वर्तन्ते, तासामपि उत्पत्तिस्थानं वर्तते, ताः अपि एवं नैसर्गिकरूपेण ततः एव आरब्धाः वर्तन्ते। आम्, प्रकारान्तरेण अर्थः ग्राह्यः। शिवः नाम ईश्वरः, तदेव उपादानकारणभूतः तु स एव खलु। जीवः, प्रकृतिः वा यत्किमपि तत्र जायमानं वर्तते अस्मिन् जगति, चेतने वा अचेतने वा यत्किमपि जायमानं वर्तते अथवा यत्किमपि वर्तते, तस्य परमकारणं तु ईश्वर एव खलु। अतः तस्य ईश्वरस्य नाम तद उत्पत्तिस्थानं यद् वर्तते गङ्गायाः, तदपि तत्रापि कारणरूपः ईश्वरः एव वर्तते। अतः मुख्यतया उत्पत्तिस्थानं तु सर्वस्यापि ईश्वरः एव। अतः तत्र गङ्गायाः ततः
प्रभवः इत्यत्रापि कारणम् ईश्वरः एव इति प्रकारान्तरेण अर्थं पुरस्कृत्य अपि समन्वयं शक्यते। परन्तु केचन अत्र उत्पत्त्यर्थम् अपि स्वीकुर्वन्ति। अतः यतोहि तत्रैव पर्वतेषु एव सा गङ्गा नदी उत्पन्ना भवति, ततः एव अग्रे प्रवहति इत्यस्ति। व्याख्यात्र पौराणिक दृष्ट्या अत्र व्याख्यानं कृतं वर्तते। मूले तु यद्यपि सा चर्चा नास्ति, तत्र प्रकाशते इत्यर्थः इत्युक्तं तावदेव। कथयति तदाह प्रकाशते इत्यर्थः, प्रथमं प्रकाशते इति यावत् कथयति। अतएव हिमवती प्रकाशते इत्यत्र न भवति इति। हिमवती अयं कश्चन प्रयोगः वर्तते। अत्र अपादानत्वं हिमवतः न भवति इति भावः इत्युच्यते। अतः इति व्याख्यात्र उच्यते। हिमवतः गङ्गा प्रभवति इत्येव तत्र इत्यत्रैव अपादानत्वं हिमवतः भवति इति भावः। अग्रे कथयति एतेन जनिकर्तुः इत्यनेन ध्रुवोपाये पादानम् इत्यनेन च गतार्थत्वं निरस्तम्। नाम ताभ्याम् एव सूत्राभ्याम् अत्र अपादानत्वं सम्भवति इति नास्ति। कथयति भाष्ये तु अपक्रामति इत्यर्थमाश्रित्य ध्रुवोपायपादानम् इत्यनेनैव सिद्धमिति स्थितम्। अपि च इदमपि सूत्रं प्रत्याख्यातम्। ध्रुवोपायपादानम् इत्यनेनैव सिद्धं यदि तर्हि तत् प्रत्याख्यानम् इत्येव खलु सम्पन्नं। तर्हि भाष्यमते इदमपि सूत्रं नापेक्षितम् इति भावः। सम्यक् इति अस्ति कश्चन अत्रत्यः विशेषः। अधुना वयम् अग्रिमं तत्र सूत्रं नास्ति, वार्तिकम् अस्ति। ल्यब्लोपे पञ्चमी इति असकृत् श्रुतम् अस्माभिः पूर्वं, भवन्तः स्मरेयुः एवं खलु। अतः ल्यब्लोपपञ्चमी पठनम् अधुना अस्माभिः अत्र क्रियते। तदर्थं वार्तिकं वर्तते। ल्यब्लोपे कर्मण्यधिकरणे च इत्यस्ति। ल्यपः लोपः ल्यब्लोपः, तस्मिन् ल्यब्लोपे कर्मणि सप्तम्यन्तं, ल्यब्लोपे इत्यपि सप्तम्यन्तं, कर्मणि अधिकरणे इति एतत् पदद्वयमपि अकारान्तस्य सप्तम्यन्तं च इति अव्ययम्। कथयति व्याख्याता ल्यवन्तस्य लोपे अदर्शने, लोपे नाम अदर्शने, इतोपि सरलतया कथयति अप्रयोगे, लोपे नाम अप्रयोगे सति गम्यमान तदर्थं प्रति कर्मणि अधिकरणे च पञ्चमी वाच्या इति वार्तिकस्य अर्थः भवति। ल्यपः लोपे सति तत्र या क्रिया भवति तस्याः क्रिया, तां क्रियां प्रति यः यत् कर्म भवति अधिकरणं वा भवति, तादृशे कर्मकारके अधिकरणकारके वा पञ्चमी विभक्तिः भवति इति उदाहरणे इतोपि स्पष्टता अत्र भविष्यति। सम्यक्। प्रासादात् प्रेक्षते, आसनात् प्रेक्षते इति उदाहरणद्वयं वर्तते। एवं खलु। किं कथयति व्याख्याता, सः तु साक्षात् अग्रे गतः, जिह्रेति, श्वशुरात् जिह्रेति। तत्पश्चात् आदौ वयम् उदाहरणं पश्यामः। प्रासादात् प्रेक्षते, प्रेक्षते नाम पश्यति, आसनात् प्रेक्षते, प्रेक्षते नाम पश्यति। प्रासादात् प्रेक्षते अर्थात् मूले पश्यन्तु, प्रासादम् आरुह्य प्रेक्षते इति खलु। प्रासादम् आरुह्य प्रेक्षते इत्यस्ति। प्रकृते तदेव नाम प्रासादः, प्रासादः नाम राजगृहविशेषः। प्रासादं नाम तदुपरि आरोहणं कृत्वा पश्यति। प्रासादम् आरुह्य, अस्य अर्थः कः?
प्रासादात् प्रेक्षते इत्यस्य अर्थः कः? प्रासादम् आरुह्य प्रेक्षते। अत्र अर्थकथनवाक्ये अर्थात् प्रासादम् आरुह्य प्रेक्षते इत्यत्र अर्थकथनवाक्ये तत्र मूले यद्यपि प्रासादमारुह्य आसने उपविश्य प्रेक्षते इति एकेन वाक्येन उदाहरणद्वयम् उक्तं वर्तते। नाम उदाहरणद्वयस्य अर्थः एकेनैव वाक्येन उक्तः वर्तते। अहं विभज्य कथयन्नस्मि। सम्यक्। तर्हि तत्र तदेव नाम प्रासादम् आरुह्य प्रेक्षते इति प्रासादात् प्रेक्षते इत्यस्य अर्थः भवति। प्रकृते आरुह्य इत्यस्य ल्यबन्तस्य प्रयोगः यदा कर्तुं नेष्यते तदा तस्य ल्यबन्तस्य लोपः अङ्गीक्रियते। एतद्विधानसामर्थ्यात् अत्र पृथक्तया लोपविधायकं शास्त्रम् अथवा सूत्रं तथा किमपि नास्ति। ल्यबन्तस्य नाम ल्यबन्तस्य अविवक्षा अस्ति। ल्यबन्तस्य अविवक्षा यदि अस्ति तर्हि तत्र आरोहणक्रिया या ज्ञायते ल्यबन्तेन तस्याः क्रियायाः यत् कर्म वर्तते किं वर्तते? प्रासादः वर्तते। तस्मिन् कर्मणि पञ्चमी विभक्तिः भवति। अतः प्रासादात् प्रेक्षते इति तत्र पञ्चमी विभक्तिः भवति। अतः ल्यब्लोपे कर्मणि पञ्चमी विभक्तिः एषा भवति। ल्यब्लोपपञ्चमी इति उच्यते। ल्यब्लोपः नाम प्रकृते अप्रयोगः इत्युक्तं पूर्वम्। अतः केन लोपः इति न शङ्कनीयं। प्रयोगः अप्रयोगश्च वक्तुः अधीनः भवति। सम्यक्। उदाहरणान्तरं पश्यन्तु। आसन उपविश्य इति। आसने उपविश्य प्रेक्षते नाम आदौ आसने उपविशति तदनन्तरं प्रेक्षते नाम पश्यति। आसने उपविश्य इदानीम् अत्र ल्यबन्तं वर्तते उपविश्य तेन उपवेशनक्रिया ज्ञायते। तस्याः उपवेशनक्रियायाः आधारः कः इति चेत् आसनं वर्तते। तच्च किम् अधिकरणं वर्तते। अतः ल्यब्लोपे अर्थात् ल्यबन्तस्य अप्रयोगे सति तस्य आसनरूपस्य अधिकरणस्य अपादानत्वं सम्पद्यते। अपादानत्वात् पञ्चमी विभक्तिः भवति। न अपादानत्वं सम्पद्यते इति न, परन्तु तस्मिन् अधिकरणे पञ्चमी विभक्तिः भवति। तावदेव उपपदपञ्चमी एषा वक्तुं शक्या। एषा अपादानपञ्चमी नास्ति। नैव उपपदपञ्चमी अपि न। एषा कर्मपञ्चमी अधिकरणपञ्चमी च वर्तते इति विशेषः। कर्मणि पञ्चमी अधिकरणे च पञ्चमी कारकपञ्चमी एव एषा। उपपदविभक्तिरपि वक्तुं न शक्यते। अतः पश्यन्तु कर्मणि पञ्चमी विभक्तिः अपि भवति अधिकरणे अपि पञ्चमी विभक्तिः भवति। परन्तु कानिचन विशिष्टानि अपेक्षितानि निमित्तानि तत्र भवेयुः इति तु इमानि उदाहरणानि दृष्टानि। अग्रे इतोपि उदाहरणमस्ति। श्वशुरात् जिह्रेति। एवं खलु। तत्र लज्जते जिह्रा नाम जिह्रेति नाम लज्जते इत्यर्थः। नाम लज्जां करोति। तत्र नूतना वधूः यदा गृहमायाति तदा उत्तरेषु तु अस्मिन् काले अवगुण्ठनपरम्परा भवति। क्वचित् सर्वत्र न, क्वचित् ग्रामादौ अवगुण्ठनं संस्थाप्य तथापि श्वशुरस्य पुरतः न आयाति। नाम लज्जते, लज्जां करोति वधूः इति कथयति। तर्हि पश्यन्तु। श्वशुरात् जिह्रेति कोऽर्थः? श्वशुरं वीक्ष्य इत्यर्थः। नाम श्वशुरं वीक्ष्य जिह्रेति। श्वशुरं वीक्ष्य लज्जते इति भावः। तर्हि प्रकृते श्वशुरः वीक्ष्य नाम दृष्ट्वा दर्शनक्रियायाः वीक्षणक्रियायाः श्वशुरः
कर्म वर्तते। इदानीं ल्यबन्तस्य वीक्षे इत्यस्य अप्रयोगे सति अस्मिन् कर्मणि पञ्चमी विभक्तिः भवति। अतः श्वशुरात् जिह्रेति इत्युच्यते। व्याख्याता कथयति अस्य उदाहरणस्यापि विषयः सम्पन्नः। अधुना अग्रे कश्चन विशेषः वर्तते। नन्वत्र ल्यबन्तस्य प्रयोगाभावात् कथं तदर्थं प्रति कर्माद्यवगतिरिति अवगतिः इत्यत आह। नाम प्रकृते प्रासादम् आरुह्य पश्यति अथवा प्रेक्षते, आसने उपविश्य प्रेक्षते, श्वशुरं वीक्ष्य लज्जते इत्यादिषु ल्यबन्तं पदं तु अस्मदादिभिः तस्य अर्थ स्पष्टतायै प्रयुज्यते। परन्तु प्रयोगः कः? मूलतः प्रयोगस्तु आसनात् प्रेक्षते, क्षन्तव्यः, प्रासादात् प्रेक्षते, आसनात् प्रेक्षते, श्वशुरं वीक्ष्य इत्येवमेव खलु मूलतः प्रयोगः। अतः तदेव कथ्यते। नाम ल्यबन्तस्य प्रयोगाभावात् कथं तदर्थं प्रति कर्माद्यवगतिः। नाम ल्यबन्तः न प्रयुज्यते वा प्रयोगे, तर्हि कर्माद्यवगतिः कथं स्यात् इति चेत् कथयति गम्यमानापि इति पूर्वम् इदं वार्तिकत्वेन पठितं खलु। गम्यमानापि क्रिया कारकविभक्तीनां निमित्तं, गम्यमानापि क्रिया कारकविभक्तौ प्रयोजिका भवति तृतीया प्रपञ्चने हेतुतृतीयाप्रपञ्चनसमये अलं श्रमेण साध्यं नास्ति इत्यर्थः इति पठितं खलु। तत्र श्रमः साधनक्रियां प्रतिकरणं भवति इति पठितं खलु। अतः प्रकृतेपि ल्यबन्तक्रियाः गम्यमानाः भवन्ति। नाम प्रकरणादिना इत्यर्थः। नाम तत् सन्दर्भः कः? तत्र सन्दर्भादिकं दृष्ट्वा गम्यमानापि क्रिया एवं खलु। आरुह्य आरोहणक्रिया, उपविश्य उपवेशनक्रिया, वीक्ष्य वीक्षणक्रिया इत्यादयः क्रियाः प्रकरणादिना तत्र ग्राह्याः। कथयति गम्यमानापि इत्यस्य प्रयोजनमाह। नाम गत उदाहरणेषु अपि सङ्गतिः द्रष्टुं शक्या। विशेषेण किञ्चन उदाहरणम् इतोपि अग्रे कथयन्नस्ति। किं कस्मात् त्वं नद्याः इति कथयति आगतोऽसि गम्यमानक्रियाम् क्रियापेक्षम् अपादानत्वमिति भावः इति उच्यते। एवं खलु आगतोऽसि इति कथयति। एषा गम्यमानक्रिया वर्तते। गम्यमानक्रियापेक्षम् अपादानत्वं। तर्हि किं पृच्छते? कस्मात् त्वं। तत्र एवं पृष्टे सति कश्चन अस्माकं पुरतः आगतश्चेत् एतावदेव पृच्छामः कस्मात् त्वं। तर्हि श्रोता तत्र या क्रिया नोक्ता अथवा प्रकरणादिना या क्रिया तत्र अवगम्यमाना वर्तते, गम्यमाना वर्तते वा, तां क्रियां विचिन्त्य तत्र उत्तरं ददाति, अवगच्छति च। किं कस्मात् त्वम् आगतोऽसि इति पृच्छन्नसि एषः पृष्टा इति सः बोधं करोति। नाम गम्यमानाम् अथवा प्रकरणादिना अवगम्यमानां क्रियां पुरस्कृत्य सः प्रश्नस्य आशयं जानाति, उत्तरं ददाति। नद्याः इत्युत्तरं मूले पश्यन्तु, नद्याः पञ्चमी अस्ति। कस्मात् त्वमिति प्रश्ने अपि अपादानत्वात् पञ्चमी अस्ति, नद्याः इत्यत्रापि अपादानत्वात् पञ्चमी अस्ति। कथयति आगतोऽस्मि इति गम्यमानक्रियापेक्षम् अपादानत्वम् इति भावः। सोऽपि तावदेव कथयति नद्याः। तर्हि प्रष्टा तत्र गम्यमानां क्रियाम् अध्याहृत्य अर्थं कथयति, अर्थम् अवगच्छति। किम् आगतोऽस्मि इति। नाम नद्याः आगतोऽस्मि इति सा विवक्षति इति भावः। तद्वदेव प्रासादात् प्रेक्षते, आसनात् प्रेक्षते, श्वशुरात् जिह्रेति इत्यादिषु अपि आरुह्य उपविश्य वीक्ष्य इत्यादयः ल्यबन्तक्रियाः प्रकरणानुरोधेन तत्र अवगन्तव्याः इति भावः। समीचीनम्।
इति एतावान् विशेषः ल्यब्लोपपञ्चमी प्रपञ्चे वर्तते। अधुना वयम् अत्र अग्रिमं वार्तिकं पठामः। कथयति यतश्चेति इत्यस्ति खलु। कथयति मूले द्रष्टव्यं वार्तिकं। यतश्चाध्वकालनिमानं ततः पञ्चमी। क्वचित् निर्माणम् इत्यपि पाठः वर्तते। यतश्चाध्वकालनिर्माणम् इत्येवमपि, परन्तु बालमनोरमाकारस्य मतेन यतश्चाध्वकालनिमानं ततः पञ्चमी इति प्रयोगः उच्यते। तत्र कथयति यतः इति तृतीयार्थे तसिः, सार्वविभक्तिकस्तसिः इति अग्रे पठिष्यते। वार्तिकस्य अर्थः द्रष्टव्यः, पदपरिचयः प्राप्तव्यः खलु। नाम यतः इति अव्ययं भवति, तसि प्रत्ययान्तम् अव्ययं भवति, तसि इत्यस्य तस् इति अवशिष्यते। परन्तु अत्र तस् इति वर्तते, तत् तृतीयार्थे वर्तते। तृतीयायाः अर्थः कः भवति? करणम् अपि भवति, कर्ता अपि भवति। कर्तृकरणयोस्तृतीया इत्यत्र पठितम्। अत्र कः अस्ति? तद् ज्ञास्यते अचिरेण। नाम कः अर्थः वर्तते तद् अचिरेण अग्रे ज्ञास्यते। कथयति यतः इति तृतीयार्थे तसिः इत्युक्तं खलु। अग्रे कथयति येन अवधिना अन्यानि पदानि कानि सन्ति? अध्वकालनिमानम्, अध्वा च कालश्च, अध्वकालौ तयोः निमानम् अध्वकालनिमानं, ततः पञ्चमी वर्तते। अत्र तत्र एवमपि पाठः क्वचित् दृश्यते। ततः पञ्चमी, ततः इत्यत्रापि तस् प्रत्ययः वर्तते पञ्चम्यर्थे। पञ्चमी इति प्रथमान्तं वर्तते। अधुना अर्थं कथयति वार्तिकस्य अस्य। कथयति येनावधिना अध्वनः कालस्य वा निमानम् अर्थात् परिच्छेदः अर्थात् इयत्ता गम्यते। ततः पञ्चमी वाच्या इत्येकं वाक्यं। तत्र पञ्चमीति पाठे अपि अयमेव अर्थः। नाम तत्र पञ्चमी एवं पाठभेदः दृश्यते, तादृशपाठे अपि अयमेव अर्थो भवति। नाम येन अवधिना अध्वनः कालस्य निमानम् अर्थात् परिच्छेदः अर्थात् इयत्ता अर्थात् एतावान् वर्तते अयम् अध्वा अथवा अयं कालः एतावान् वर्तते इति। एतावान् तस्य परिमाणविशेषः अथवा इयत्ताविशेषः अथवा परिच्छेदविशेषः अथवा निमानविशेषः येन अवधिना गम्यते। ततः नाम तद् अवधिवाचकात् शब्दात् पञ्चमी विभक्तिः वक्तव्या इति कथयति। तत्र पञ्चमी इति अस्तु तदुक्तमेव। उदाहरिष्यते अग्रे। वनात् ग्रामः योजनं योजने वा इति युगपदेव अग्रे उदाहरिष्यते। तत्र अवधिवाचकः शब्दः भवति वन इति, तस्मात् पञ्चमी विभक्तिः भवति इति अग्रे उदाहरिष्यते। परन्तु तत्र इतोपि केचन विशेषाः सन्ति, अतः वार्तिकान्तरमपि वार्तिकद्वयम् इतोपि व्याख्याय ततः परम् उदाहरणविषये चर्चा करिष्यते। अतः पठितम् एतद् वार्तिकं मनसि संस्थाप्य अग्रिमस्य वार्तिकस्य अर्थम् अत्र पश्यामः। कथयति तद्युक्तादिति इत्यस्ति खलु। तद्युक्तादध्वनः प्रथमा सप्तम्यौ इति खलु। तेन युक्तः तद्युक्तः, तस्मात् तद्युक्तात् अध्वनः पञ्चम्यन्तं पदं भवति। अध्वन् शब्दस्य प्रथमा सप्तम्यं, प्रथमा च सप्तमी च प्रथमा सप्तम्यं। सम्यक्। ततः तत्र अग्रे कोऽर्थः? तद्युक्तात् तद्युक्ता नाम तेन युक्ता, तेन केन? तेन पञ्चम्यन्तेन, यथा वनमिति अवधि इत्युक्तं खलु।
पञ्चम्यन्तेन युक्तात् नाम अन्वितात् नाम तेन सह सम्बन्धः यदा भवति कस्य अध्ववाचकस्य अध्ववाचकात् कथ्यते अध्ववाचिनः प्रथमासप्तम्यौ वाच्ये इति द्वितीयं वाक्यं प्रथमासप्तम्यौ वक्तव्यम् अतः अध्वशब्दात् तु अवधिभूतात् शब्दात् तु पञ्चमी विभक्तिः अध्ववाचकशब्दः यः वर्तते तस्मात् प्रथमा विभक्तिः सप्तमी च विभक्तिः भवति सम्यक्। इदानीम् अवशिष्टः कालवाचकः शब्दः यश्च प्रथमवार्तिके परिगणितः तस्मात् का विभक्तिः भवति इत्येतदर्थम् अग्रिमं वाक्यं वर्तते कथयति कालात् च सप्तमी वक्तव्या मूले कालात् सप्तमी च वक्तव्या मूले अस्ति खलु इति वाक्यान्तरं नाम कालात् सप्तमी वक्तव्या इति अन्यत् एकं वाक्यम् अस्ति इति भावः सम्यक् कथयति तद्युक्तात् इति अनुषज्यते नाम तद्युक्तात् कस्मात् अवधि वाचिनः तद्युक्ता नाम पञ्चम्यन्तेन युक्तात् इति भावः तदेव तेन पञ्चम्यन्तेन अन्वितात् पञ्चम्यन्तं किं तदेव तत्र अवधिवाचकः यः वर्तते वनम् इति यद् वर्तते मूले तेन पञ्चम्यन्तेन अन्वितात् कालवाचिनः सप्तमी वक्तव्या इत्यर्थः तस्मात् तु कालवाचकश्चेत् तस्मात् तु सप्तमी विभक्तिः वक्तव्या इति उदाह्रियते किं वनात् ग्रामो योजनं योजने वा एवं खलु तर्हि अत्र तदेव अवधिभूतः शब्दः वन इति नाम यस्मात् ग्रामस्य इयत्ता निमानं वा क्षन्तव्यः योजनस्य इयत्ता ग्रामं वा नाम मार्गस्य अध्वनः इयत्ता निमानम् अथवा छेदः कियान् वर्तते इति वा निर्णीयते कस्मादारभ्य वनादारभ्य अतः वनात् ग्रामः योजनं योजने वा तर्हि अवधिवाचकात् शब्दात् तु पञ्चमी सम्यक् तद्युक्तादध्वनः नैव यतश्चाध्वकालनिमानं ततः पञ्चमीम् अध्ववाचकशब्दः यः वर्तते योजन तस्मात् प्रथमा सप्तमी प्रथमा इति चेत् योजनं नपुंसकलिङ्गे तत् सप्तमी इति चेत् योजने अतः वनात् ग्रामः योजनम् अस्ति इति किमपि काचित् क्रिया अध्यार्तुं शक्यते वनात् ग्रामः योजने अस्ति इति उभयथापि वक्तुं शक्यते इति भावः व्याख्याता अत्र व्याख्याति किम् अत्र योजनात्मकम् अध्वपरिमाणं वनेन पूर्वावधिना परिच्छिद्यते पूर्वावधिः भूतः अत्र पूर्वावधिभूतम् अत्र वनं भवति इति कस्मात् आरभ्य योजनम् इति आकाङ्क्षोत्थानात् इति नाम कस्मात् आरभ्य योजनम् अस्ति इति चेत् तर्हि तत्र वनं निर्णीयते वनम् अवधित्वेन स्वीक्रियते इति भावः कथयति योजने योजनमिति प्रथमासप्तम्योः अपि स्वोत्तर अव्यवहितदेशवृत्तित्वम् अर्थः इति नाम इतः आरभ्य वनम् इत्यतः आरभ्य तत्र एकयोजनपरिमितः एषः ग्रामः वर्तते इति भावः वनात् एकयोजनानन्तरं ग्रामः वर्तते इति वक्तव्यं खलु तदेव नाम योजनमिति प्रथमासप्तम्योः अपि स्वोत्तर अव्यवहितदेशवृत्तित्वम् इति अर्थः नाम तद् इतोपि स्पष्टतया कथयति वनात्मकपूर्वावधिकयोजनोत्तरदेशे ग्रामः इत्यर्थः एवमेव नाम अत्र वनमारब्धम् इतः आरभ्य एकयोजनानन्तरम् अथवा एकयोजनोत्तरदेशे ग्रामः वर्तते इति भावः देशः नाम स्थलविशेषः एवं खलु कथयति अवधित्वसत्त्वेपि विश्लेषाप्रतीतेः ध्रुवम् इत्यपादानत्वाभावाद् वचनं नाम ध्रुववाये पादानत्वम् इत्यनेन अत्र अपादानत्वं न सम्भवति अतः पृथक्तया विशेषेण पञ्चमी विधानम् अत्र उक्तम् इति भावः इति तु कालवाचकात् कालवाचकात् प्रथमासप्तम्योः उदाहरणम् अवधिवाचकात् तु वनातिथि अस्ति एव इदानीम् अवधिवाचकात् पञ्चम्याः किञ्च क्षन्तव्यः कालवाचकः न अध्ववाचकात् गते उदाहरणे
पुनः वदामि अवधिवाचकात् वन इत्यस्मात् पञ्चमी अध्ववाचकात् योजन इत्यस्मात् प्रथमा अपि च सप्तम्याः उदाहरणं दृष्टम् अस्माभिः। अधुना अवधिवाचकात् तु पञ्चमी एव भविष्यति, परन्तु कालवाचकात् शब्दात् तु सप्तमी विभक्ति एव, कालात् सप्तमी च वक्तव्या इत्येतस्य उदाहरणम् अधुना पश्यामः। कथयति कार्तिक्याः आग्रहायणी मासे इति खलु उच्यते। कार्तिक्याः इति पञ्चमी अस्ति, अवधिवाचकशब्दः कार्तिकी इति भवति। आग्रहायणी मासे, नाम आग्रहायणी या वर्तते का पौर्णमासी, एका पौर्णमासी कार्तिकी वर्तते, अपरा पौर्णमासी आग्रहायणी वर्तते, पूर्णिमा इत्यर्थः। नाम कार्तिक्याः आग्रहायणी मासे, नाम यत्र कार्तिकी वर्तते पूर्णिमा, इतः एकमासात् अनन्तरं पूर्णिमा वर्तते, आग्रहायणी वर्तते। आग्रहायणी नाम तद् अग्रिमा पूर्णमासी इति भावः। व्याख्याता कथयति कार्तिक्याः मासे आग्रहायणी इत्यन्वयः। अग्रे कथयति अत्र मासात्मकं कालपरिमाणं कार्तिक्याः पूर्वावधिना परिच्छिद्यते। कार्तिक्या पूर्वावधिना परिच्छिद्यते। कार्तिकी पौर्णमासी अत्र पूर्वावधिभूता वर्तते। कालात्मकमेव अत्र अवधित्वं वर्तते। वनं तु तत्र साक्षात् तत्र स्थूलभूतं भवति, ग्रामः अपि स्थूलभूतः भवति, अतः अत्र सूक्ष्मावधयः कालपरतः अत्र अवधिः वर्तते, सूक्ष्मावधिः वर्तते। कथयति कस्मादारभ्य मासे इति आकाङ्क्षोत्थाना, नाम कस्मादारभ्य मासे इति चेत् कार्तिक्याः आरभ्य मासे पूर्णमासी वर्तते। कस्य मासे इति सप्तम्यास्तु स्वोत्तर अव्यवहितकालवृत्तित्वम् अर्थः। नाम इतः आरभ्य एकमासानन्तरम् अथवा एकमासात्मके काले अतीते तदनन्तरम् अग्रिमा आग्रहायणी, नाम अग्रिमा पूर्णमासी वर्तते इति भावः। कथयति कार्तिकपौर्णमास्यात्मकपूर्वावधिकमासोत्तरकाले मार्गशीर्षपौर्णमासी इत्यर्थः। इतोपि सरलतया कथयति, नाम कार्तिकी पौर्णमासी यदा वर्तते ततः एकमासानन्तरं मार्गशीर्षपौर्णमासी वर्तते इति तत्र उच्यते। तर्हि त्रयाणां वार्तिकानां युगपदेव अत्र अस्माभिः पठनं कृतम् इति बुद्धौ स्थापयामः। ततः अग्रिमं सूत्रम् अत्र अस्माभिः पठनीयं वर्तते। अग्रे सूत्रं वर्तते एवम् अन्यारादितरर्थे दिक्छब्दाञ्चूत्रपदाजा हि युक्ते इति उपपदपञ्चमी एतेन विधास्यते। तत्र पदच्छेदविषये व्याख्याता कथयिष्यति। सामान्येन पदपरिचयम् अत्र प्राप्नुमः। प्रकृते अन्यारादितरर्थे दिक्छब्दाञ्चूत्रपदाजा हि युक्ते इति एकं पदं सप्तम्यन्तं पदं भवति। एकपदात्मकमेव इदं सूत्रं भवति। अपादाने पञ्चमी इत्येतस्मात् सूत्रात् पञ्चमी इत्यनुवर्तते। तत्र युक्ते इति श्रूयते खलु सूत्रे, तत्र कथयति व्याख्याता युक्ते इति भावे क्तः, नाम भावे क्तप्रत्ययः वर्तते। एभिर्योगे, नाम अन्यारादितरर्थे दिक्शब्दाञ्चूत्रपदाजा हिभिः योगे, तत्र कथयति व्याख्याता पश्यन्तु विभज्य अन्य आरात् इतर ऋते दिक्शब्द अञ्चूत्रपद आच आहि एतैः अष्टभिः योगे सतीत्यर्थः। अन्यश्च आराच्च इतरश्च ऋते च दिक्शब्दश्च अञ्चूत्रपदञ्च आच्च आहिश्च एवं खलु। अतः इतरेतरयोगद्वन्द्वः अत्र
द्रष्टव्यः। सम्यक्। अन्यारादितृतीय दिक्शब्दान् चतुर्पदा पदाजाहयः अन्यारादितृतीय दिक्शब्दान् चतुर्पदा जाहिभिः युक्ते अन्यारादितृतीय दिक्शब्दान् चतुर्पदा जाहि युक्ते एवम् इतरेतरयोगद्वन्द्वः अत्र अस्ति। सम्यक्। इतः अग्रे के विशेषाः, कानि उदाहरणानि, तत्सर्वं वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य युक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च कारकप्रकरणस्यास्य अस्माकं क्रमे एषः 27तमः पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः।